श्रीगोपालस्तवराजस्तोत्रम् विनियोगः। ओम अस्य श्री गोपालस्तवराज मंत्रस्य श्रीनारद ऋषिः अनुष्टुप् छन्दः। श्रीकृष्णः परमात्मा देवता श्रीकृष्ण प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। सजलजलदनीलं दर्शितोदारशीलं करतलधृतशैलं वेणुवाद्यैरसालं व्रजजनकुलपालं कामिनीकेलिलोलं तरुणतुलसीमालं नौमि गोपालबालं। श्रीगोपालाय नमः। ध्यानं समर्पयामि। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं। स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमाला विभूषितं गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहं मन्दमारुतसंशोभ चलिताम्बरसञ्चयं रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्ना रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनैः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेते भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम्। श्रीनारद उवाच। नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमाला विभूषितं गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहं मन्दमारुतसंशोभ चलिताम्बरसञ्चयं रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः। वल्लवीवदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः
यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तम् क्वचिद् गोपान् व्याहरन्तम् गवाम् गणम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितम् वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्था हेममण्डपिकागतम् वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितम् रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् परात्परम् य एवम् चिन्तयेद्देवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यम् तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामम् नीलेन्दीवरलोचनम् वल्लवीनन्दनम् वन्दे कृष्णम् गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलम् मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तम् पुनः पुनः वल्लवी वदनाम्भोज मधुपानमधुव्रतम् शोभयन्तम् मनस्तासाम् सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तम् क्वचिद् गोपान् व्याहरन्तम् गवाम् गणम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितम् वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्था हेममण्डपिकागतम् वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितम् रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् परात्परम् य एवम् चिन्तयेद्देवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यम् तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम्
श्रीनारद उवाच नवीननीरदश्यामम् नीलेन्दीवरलोचनम् वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलम् मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तम् पुनः पुनः वल्लवीवदनाम्भोज मधुपानमधुव्रतम् शोभयन्तम् मनस्तासाम् सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तम् क्वचिद्गोपान् व्याहरन्तम् गवाङ्गणम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितम् वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्था हेममण्डपिकागतम् वसन्तकुसुमामोदा सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितम् रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् परात्परम् य एवम् चिन्तयेद्देवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यम् तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेते भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामम् नीलेन्दीवरलोचनम् वल्लवीनन्दनम् वन्दे कृष्णम् गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलम् मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तम् पुनः पुनः वल्लवीवदनाम्भोज मधुपानमधुव्रतम् शोभयन्तम् मनस्तासाम् सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तम् क्वचिद्गोपान् व्याहरन्तम् गवाङ्गणम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितम् वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्था हेममण्डपिकागतम् वसन्तकुसुमामोदा सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये
स्थितं रासरसो सुखम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् परात्परम् य एवं चिन्तयेद्देवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामम् नीलेन्दीवरलोचनम् वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलम् मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटि किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तम् पुनः पुनः वल्लवी वदनाम्भोज मधुपानमधुव्रतम् शोभयन्तम् मनस्तासाम् सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तम् क्वचिद्गोपान् व्याहरन्तम् गवाम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितम् वृन्दावने क्वचित् रत्नभूधर संलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्था हेममण्डपिकागतम् वसन्तकुसुमामोदा सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितम् रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानम् परात्परम् य एवं चिन्तयेद्देवम् भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामम् नीलेन्दीवरलोचनम् वल्लवीनन्दनम् वन्दे कृष्णम् गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलम् मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटि किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः
लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवी वदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्ना रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनैः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेते भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमाला विभूषितं गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गदतुलाकोटे किरीटोज्ज्वलविग्रहं मन्दमारुतसंशोभ चलिताम्बरसञ्चयं रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनैः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवी वदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधर संलग्ना रत्नासन परिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनैः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः
त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम्। श्रीनारद उवाच नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमाला विभूषितं गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गदतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंशोभ चलिताम्बरसञ्चयं रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवीवदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहं कल्पपादपमध्यस्थ हेममण्डपिकागतं वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकं सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकं खण्डिताखण्डलोन्मुक्ता मुक्तासारघनाघनं वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितं कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितं नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परं य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितं राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम्। श्रीनारद उवाच नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणं स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजं कदम्बकुसुमोद्बद्ध वनमाला विभूषितं गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलं स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसं हेमाङ्गदतुलाकोटि किरीटोज्ज्वलविग्रहं मन्दमारुतसंशोभ चलिताम्बरसञ्चयं रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवीवदनाम्भोज मधुपानमधुव्रतं शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परं विचित्राम्बरभूषाभिर्गोपनारीभिरावृतं प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकं योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणं कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्ना
रत्नासनपरिग्रहम् कल्पपादपमध्यस्थ हेममण्डपिकागतम् वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परम् य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद उवाच नवीननीरदश्यामं नीलेन्दीवरलोचनं वल्लवीनन्दनं वन्दे कृष्णं गोपालरूपिणम् स्फुरद्बर्हिदलोद्बद्ध नीलकुञ्चितमूर्धजम् कदम्बकुसुमोद्बद्ध वनमाला विभूषितम् गण्डमण्डलसंसर्गे चलत्कुञ्चितकुन्तलम् स्थूलं मुक्ताफलोदार हारोद्योतितवक्षसम् हेमाङ्गदतुलाकोटि किरीटोज्ज्वलविग्रहम् मन्दमारुतसंशोभ चलिताम्बरसञ्चयम् रुचिराष्टपुटन्यस्त वंशे मधुरनिस्वनेः लसद्गोपालिका चेतो मोहयन्तं पुनः पुनः वल्लवी वदनाम्भोज मधुपानमधुव्रतम् शोभयन्तं मनस्तासां सस्मेरापाङ्गवीक्षणैः यौवनोद्भिदेहाभिः संसक्ताभिः परस्परम् विचित्राम्बरभूषाभिर्गोपनारीभिरावृतम् प्रभिन्नाञ्जनकालिन्दे जलकेलिकलोत्सुकम् योधयन्तं क्वचिद् गोपान् व्याहरन्तं गवां गणम् कालिन्दे जलसंसर्गे शीतलानिलसेविते कदम्बपादपच्छाये स्थितं वृन्दावने क्वचित् रत्नभूधरसंलग्ना रत्नासनपरिग्रहम् कल्पपादपमध्यस्थ हेममण्डपिकागतम् वसन्तकुसुमामोद सुरभिकृतदिङ्मुखे गोवर्धनगिरौ रम्ये स्थितं रासरसोत्सुकम् सव्यहस्ततलन्यस्त गिरिवर्यातपत्रकम् खण्डिताखण्डलोन्मुक्त मुक्तासारघनाघनम् वेणुवाद्यमहोल्लास कृतहुङ्कारनिस्वनेः सवत्सैरुन्मुखः शश्वत् गोकुलैरभिवीक्षितम् कृष्णमेवानुगायाद्भिस्तच्चेष्टावशवर्तिभिः दण्डपाशोद्यतकरैर्गोपालैरूपशोभितम् नारदाद्यर्मुनिश्रेष्ठैर्वेदवेदाङ्गपारगैः प्रीतिसुस्निग्धया वाचा स्तूयमानं परात्परम् य एवं चिन्तयेद्देवं भक्त्या संस्तौति मानवः त्रिसन्ध्यं तस्य तुष्टोऽसौ ददाति वरमीप्सितम् राजवल्लभतामेति भवेत् सर्वजनप्रियः अचलां श्रियमाप्नोति स वाग्मी जायते ध्रुवम् श्रीनारद पञ्चरात्रे ज्ञानामृतसारे चतुर्थरात्रे गोपालस्तवराजः श्रीगोपालार्पणमस्तु।